श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री प्रादुगा सहस्रम प्रभावत्पत्तदिः तृतीया। प्रणमन्ति नवादितेर्विपागात् य इमे रङ्गनरेन्द्र पादुके त्वाम् उपजातम् अनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशव पादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं विपर्त्ययः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसहधर्मचारिणी पादुके निखिलपादकच्छिदम् त्वामशेष जगताम् अधीश्वरी भावयामि भरतादिदेवताम् चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपद्याः कृतादर केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वाम् त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानां श्रीराज्यदोष प्रशमाय नूनं निर्दिश्य सेनाथ विशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयं भक्तैरजस्रं भवतीन्ददानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारा मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गै शेषासमं शेषगरुत्मदात्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहात् अनुत्तंसयतां जनानां मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णा वलयस्तदीयाः भूमिश्रुतीनां भुवनस्य दात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयं पालयितुं शमानः सर्वं सहा शौरिपदावनि त्वाम् स्थैर्यं कुलक्षोनिभृतां विधत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथिवीमहिम्ना मणिपादुके त्वं दैत्यादिपानां बलिनां किरीटा निक्षेपनं ते यदि नाभ्यनन्दन् रङ्गेश पादावनिरङ्गधाम्नः सोपानतां प्राप्य वहन्त्यमी त्वाम् शेषो गरुत्मान्मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योम सदां पदानि त्वय्यायतन्ते यदि तं न चित्रम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनि त्वम् शरण्यताया त्वमनन्यरक्षा
संदृश्यसे विश्रमभूमिरेका अन्येषु भस्मा कमलासनाद्यैर् अङ्गेषु रङ्गाधिपतेषु तेषु अधावनि त्वाम् अधिगम्य जातं पदं मुरारेरधिदैवतं नः शनं सरोजे शनपादुके यः कृतादरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं भ्रूकिं करास्तस्य पुरन्दराद्याः वहन्ति ये माधव पादुके त्वाम् उह्यन्त ये ते दिवि निर्विदाताः हंसेन नित्यं शरदप्रभासा कैलासघौरेण ककुत्मता वा रुद्रं श्रुतो देवगणसरुद्रः पद्मासनं सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यं स एष पादावनिते प्रभावः परस्य धाम्नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वाम् यतस्तवैवादिगमे प्रजाना धूरी भवत् उत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामपि अदरीकरोति पदेन विष्णो किमुतेतरेषां विसृज्य सङ्गं समुपासते त्वाम् करोषि तां किं त्वमपेतकामान् कालेन पादावनिसत्यकामान् अभ्यासयोगेन निगृह्यमानैर् अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिकं निधानम् मूर्धा ददानां मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचित् त्वामेव साक्षात् अधिदैवतं नः मूर्ध्ना सताम् अधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्ते पदवीम् अवयन्ति पादुके भवतीम् मूर्ध्ना सताम् अधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीम् अवयन्ति पादुके भवतीम् इति श्रीपादुकासहस्रे प्रभावपद्धतिः तृतीया।